बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री राधा वल्लभ लाल की जय। श्रीमद् भागवते एकादश स्कंधे अथ सप्तमो अध्यायः। श्री भगवान उवाच यदात्मां महाभाग तच्चिकीर्षितमेव मे ब्रह्मा भवो लोकपालाः स्वार्वासं मेऽभिकाङ्क्षिणः मया निष्पादितं ह्यत्र देवकार्यमशेषतः यदर्थम् अवतीर्णोऽहम् अंशेन ब्रह्मणार्थितः कुलं वै शापनिर्दग्धं न्यङ्क्षत्यन्योन्यविग्रहात् समुद्रः सप्तमे हन्येतां पुरीं चाप्लावयिष्यति यर्हेवायं मया त्यक्तो लोकोऽयं नष्टमङ्गलः भविष्यत्यचिरात् साधो कलिनापि निराकृतः नवस्तव्यं त्वयैवेह मया त्यक्ते महीतले जनोद्धर्मरुचिर्भद्र भविष्यति कलौ युगे त्वं तु सर्वं परित्यज्य स्नेहं स्वजनबन्धुषु मय्यावेश्य मनः सम्यक् समदृग्विचरस्वगां यदिदं मनसा वाचा चक्षुर्व्यां श्रवणादिभिः नश्वरं गृह्यमाणं च विद्धि माया मनोमयं पुंसो युक्तस्य नानार्थो भ्रमः सा गुणदोषभाक् कर्मा कर्म विकर्मेति गुणदोषधियोभिधा तस्माद् युक्तेन्द्रियग्रामो युक्तचित्त इदं जगत् आत्मनीक्षस्व विततम् आत्मानं मय्यधीश्वरे ज्ञानविज्ञानसंयुक्त आत्मभूतः शरीरिणाम् आत्मानुभवतुष्टात्मा नान्तरायैर्विहन्यसे दोषबुद्ध्यो भयातीतो निषेधान्न निवर्तते गुणबुद्ध्या च विहितं न करोति यथार्भकः सर्वभूतषु हृच्छान्तो ज्ञानविज्ञाननिश्चयः पश्यन्मदात्मकं विश्वं न विपद्येत वै पुनः। श्री शुक उवाच इत्यादिष्टो भगवता महाभागवतो नृप उद्धवः प्रणिपत्याह तत्त्वजिज्ञासुरच्युतम्। उद्धव उवाच योगेश योगविन्यास योगात्मन्योगसम्भव निःश्रेयसाय मे प्रोक्तस्त्यागः सन्न्यासलक्षणः त्यागोऽयं दुष्करो भूमन् कामानां विषयात्मभिः सुतरां त्वयि सर्वात्मन् न भक्तैरिति मे मतिः सोऽहं ममाहमिति मूढम् अतिर्विगाढ त्वन्मायया विरचित आत्मनिशानुबन्धे तत्त्वञ्जसा निगदितं भवता यथाहं संसाधयामि भगवन् अननुषाधिभृत्यं सत्यस्य ते स्वदृश आत्मन् आत्मनोन्यं वक्तारमीश विबुधेष्वपि नानुचक्षे सर्वे विमोहितधियस्तौ मायये मे ब्रह्मादयस्तनुभृतो बहिरर्थभावाः तस्माद्भवन्तमनवद्यम् अनन्तपारं सर्वज्ञमीश्वरं कुण्ठ विकुण्ठधिष्णयं निर्विण्णधीरहमुहा व्रजनाभितप्तो नारायणं नरसखं शरणं प्रपद्ये
श्री भगवान् उवाच प्रायेण मनुजालोके लोकतत्त्वविचक्षणाः समुद्धरन्ति ह्यात्मानम् आत्मनैवाशु भाषयात् आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः यत्प्रक्ष्यानुमानाभ्यं श्रेयोसावनुविन्दते पुरुषत्वे च मां धीराः साङ्ख्ययोगविशारदाः आविस्तरां प्रपश्यन्ति सर्वशक्त्युपबृंहितम् एकदवित्रिचतुष्पादो बहुपादस्तथा पदः बहुवयः सन्ति पुरः स्रष्टास्तासां मे पौरुषी प्रिया अत्र मां मार्गयन्त्यद्धा युक्ता हेतुभिरीश्वरं गुह्यमाणैर्गुणैर्लिङ्गैर्ग्राह्यम् अनुमानतः अत्राप्युदाहरन्तीम् इतिहासं पुरातनम् अवधूतस्य संवादं यदोरमिततेजसः अवधूतं द्विजं कञ्चिन् चचरन्तं कुतो भयं कविं निरीक्ष्य तरुणं यदुः पपृच्छ धर्मवित् यदुरुवाच कुतो बुद्धिरियं ब्रह्मन् न कर्तुः सुविशारदा यामासाद्य भवान् लोकं विद्वांश्चरति बालवत् प्रायो धर्मार्थकामेषु विवित्सायां च मानवाः हेतुनैव समीहन्ते आयुषो यस्य सहस्रियः त्वं तु कल्पः कविर्दक्षः सुभगोऽमृतभाषणः न कर्ता नेहसे किञ्चित् जडोन्मत्तपिशाचवत् जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसेऽग्निना मुक्तो गङ्गाम्भः स्थ इव दीपः तं हि नः पृच्छतां ब्रह्मन् न आत्मन्यानन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः श्री भगवान् उवाच यदुनैवं महाभागो ब्रह्मण्येन सुमेधसा पुष्टः सभाजितः प्राह प्रश्रयावनतं द्विज ब्राह्मण उवाच ये सन्ति मे गुरुवे राजन् बहवो बुद्ध्युपाश्रिताः यतो बुद्धिमुपादाय मुक्तोऽटामीहि तान् शृणु पृथिवी वायुराकाशम् आपो अग्निश्चन्द्रमा रविः कपोतोजगरः सिन्धुः पतङ्गो मधुकृद्गजः मधुहा हरिणो मीनः पिङ्गला कुरुरोर्भकः कुमारी शरकृतसर्प ऊर्णनाभिः सुपेशकृत् एते मे गुरवो राजन् चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषाम् अन्नुशिक्षमिहात्मनः यतो यदनुशिक्षामि यथा वा नाहुषात्मज तत्तथा पुरुषव्याघ्र निबोध कथयामि ते भूतैराक्रम्यमाणोऽपि धीरो दैववशानुगैः तद्विद्वान्न चलेन्मार्गात् अन्वशिक्षं चितेर्वृतं शश्वत्परार्थसर्वेहः परार्थैकान्तसम्भवः साधुः शिक्षेत भूभृत्तो नगशिष्यः परात्मतां प्राणवृत्त्यैव सन्तुष्येन् मुनिर्नैवेन्द्रियप्रियैः ज्ञानं यथा न नश्येत् नावकीर्येत वाङ्मनः विश्वेष्वाभिसंयोगी नानाधर्मेषु सर्वतः गुणदोषव्यपेतात्मा न विसज्जेत वायुवत् पार्थिवेषु हि देहेषु प्रविष्टस्तद्गुणाश्रयः गुणैर्न युज्यते योगी गन्धैर्वायुरिवात्मदृक् अन्तर्हितश्च स्थिरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन
व्याप्त्या व्यवच्छेदं संगमात्मनो मुनिर्नभस्त्वं विततस्य भावयेत् तेजोवन्मयैर्भावैर्मेघाद्यैर्वायुनैरितैः न स्पृश्यते नभस्तद्वद् कालसृष्टैर्गुणैः पुमान् स्वच्छः प्रकृतितः स्निग्धो माधुर्यस्तीर्थभूनृणां मुनिः पुनात्यपां मित्रम् ईक्षोपस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तो दुर्धर्षो दर्भाजनः सर्वभक्षोऽपि युक्तात्मा नादत्ते मलमग्निवत् क्वचित् छन्नः क्वचित् स्पष्ट उपास्यः श्रेय इक्षितां भुङ्क्ते सर्वत्र दातॄणां दहन् प्रागुत्तराशुभं स्वमायया सृष्टमिदं सदसल्लक्षणं विभुः प्रविष्ट ईयते तत्तत् स्वरूपोऽग्निरिवैधसि विसर्गाद्याः शंसानान्ता भावादेहस्य नात्मनः कलानामिव चन्द्रस्य कालेनाव्यक्तवर्त्मना कालेन ह्योघवेतेन वेगेन भूतानां प्रभवाप्ययौ नीत्वावपि न दृश्येते आत्मनोऽग्निर्यथार्चिषां गुणैर्गुणानुपादत्ते यथा कालं विमुञ्चति न तेषु युज्यते योगी गोभिर्गायो गोपतिः बुध्यते स्वेन भेदेन व्यक्तिस्थ इव तद्गतः लक्ष्यते स्थूलमतिभिरात्मा चावस्थितो अर्कवत् नातिस्नेहः प्रसंगो वा कर्तव्यः क्वापि केनचित् कुर्वन् विन्देत संतापं कपोत इव दीनधीः कपोत कश्चन्नारण्ये कृतनीडो वनस्पतौ कपोत्या भार्यया सार्धुम् उवास कतिचित् समाः कपोतौ स्नेहगुणितहृदयौ ग्रहधर्मिणो दृष्टिं दृष्टयाङ्मङ्गेन बुद्धिं बुद्ध्या बबन्धतुः शय्यासनाटनस्थान वार्ता क्रीडासनादिकं मिथुनीभूय विश्रब्धौ चेरतुर्वनराजसु यं यं वाञ्छति सा राजन् स्तपर्यन्त्यनुकम्पिता तं तं संनयत कामं कृच्छ्रेणाप्य जितेन्द्रियः कपोति प्रथमं गर्भं गृह्णति काल आगते अण्डानि शुशुवे नीडे स्वपत्युः सन्निधौ सति तेषु काले व्यजायन्ते रचिता वैवाहरे शक्तिभिर्दुर्विभाव्याभिः कोमलाङ्गतनुरुहाः प्रजाः पुपुषुतुः प्रीतौ दम्पती पुत्रवत्सलौ शृण्वन्तौ कूजितं तासां निर्वृतौ कलभाषितैः तासां पतन्त्रैः सुस्पर्शैः कूजितैर्मुग्धचेष्टितैः प्रत्युद्गमैरादीनानां पितरौ मुदमापतुः स्नेहानुबद्धहृदया वन्योन्यं विष्णुमायया विमोहितौ दीनधियौ शिशून् पुपुषतुः प्रजाः एकदा जगमतुस्तासाम् अन्नार्थं तौ कुटुम्बिनौ परितः कानने तस्मिन् अर्थिनौ चेरतुश्चिरं दृष्ट्वा तान् लुब्धकः कश्चिद् यद्रक्षातो वनेचरः जग्रहे जलमातत्ये चरतः स्वालयन्तिके कपोतश्चाकपोती च प्रजापोषेषदोत्सुकौ गतौ पोषणमादाय स्वनीडमुपजग्मतुः
कपोति स्वात्मजान् वीक्ष्य बालकाञ्जालसंवृतान् तानव्यधावत् क्रोशन्ति क्रोशतो भृशदुःखिता सासकृत्से स्नेहगुणिता दीनचित्ता जुमायया स्वयं चावध्यत शिचा बद्धान् पश्यन्तपस्मृतिः कपोतश्चात्मजान् बद्धान् आत्मनोऽप्यधिकान् प्रियान् भार्यां चात्मसमां दीनो विललापाति दुःखितः अहो मे पश्चात्तापायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य कृतार्थस्य गृहस्त्रैवर्गिको हतः अनुरूपानुकूला च यस्य मे पतिदेवता शून्ये गृहे मां सन्त्यज्य पुत्रैः स्वर्याति साधुभिः सोऽहं शून्ये गृहे दीनो मृतदारो मृतप्रजः जिजीविषे किमर्थं वा विधुरो दुःखजीवितः तांस्तथैवावृताञ्छिग्भिर्मृत्युग्रस्तान् विचेष्टतः स्वयं चाकृपणः शिक्षु पश्यन्नभ्यबुधो पतत् तं लब्ध्वा लुब्धकः क्रूरः कपोतं गृहमेधिनं कपोतीं च सिद्धार्थः प्रययौ गृहम् एवं कुटुम्बशान्तात्मा द्वन्द्वारामः पतत्रिवत् पुष्णन् कुटुम्बं कृपणः शानुबन्धो विषीदति यः प्राप्य मानुषं लोकं मुक्तिद्वारमपावृतं गृहे सुखगवत् शक्तस्तमारूढच्युतं विदुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 7मो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 8मो अध्यायः। श्री ब्राह्मण उवाच सुखम ऐन्द्रियकं राजन् स्वर्गे नरक एव च देहिनां यद् यथा दुःखं तस्मान्नेच्छेत् तद्बुधः ग्रासं सुमृष्टं विरसं महान्तं स्तोकमेव वा यद्रक्षये वा पतितं ग्रसेदाजगरो क्रियः सहिताहानि भूरिणि निराहारोऽनुपक्रमः यदि नोपन्मेद्ग्रासो महाहिरिविदिष्टभुक् ओजः सहो बलयुतं बिभ्रद्देहं कर्मकं शयानो निद्रश्च नेहेतेन्द्रियवानपि मुनिः प्रसन्न गंभीरो दुर्विगाह्यो गुरुत्या अनन्तपारोह्यक्षोभ्यः स्तमितो दिवार्णवः समृद्धकामो हीनो वा नारायणपरो मुनिः नोत्सर्पेत न शुष्येत शरद्भिर्विषागरः दृष्ट्वा स्त्रियं देवमाया तद्भावैर्जितेन्द्रियः प्रलोभितः पतन्त्यन्धैः तमस्यग्नौ पतङ्गवत् यो सिद्धिरन्याभरणाम्बरादि द्रव्येषु माया रचितेषु मूढः प्रलोभितात्मा ह्युपभोगबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं ग्रसेद् ग्रासं देहो वर्तेति यावता ग्रहान् हिंसन्नातिष्ठेत् वृत्तिं माधुकरीं मुनिः अणुभ्यश्च महदभ्यश्च साष्टेभ्यः कुशलो नरः सर्वतः सारमादद्यात् पुष्पेभ्य इव षट्पदः सायन्तनं स्वस्तनं वा न सङ्गृह्णीत भिक्षितं पाणिपात्रोदरामत्रो मक्षिकेव न सङ्ग्रही सायन्तनं स्वस्त
कीर्तनं वा न संग्रहणेत भिक्षुकः मक्षिका इव संग्रहणं सहतेन विनश्यते पदापि युवतीं भिक्षुर्न स्पृशेद दारवीमपि स्पृशन् करीबध्येत् करिण्या अंगसंगतः नाधिगच्छेत् स्त्रियं प्राज्ञः कर्हिचिन्मृत्युमात्मना बुलाधिकैः सहन्येत गजैरन्यैर्गजो यथा न देयं नोपभोग्यं च लुब्धैर्यद् दुःखसञ्चितं पुङ्क्ते तदपि तच्छान्यो मधुहेवार्थविन्मधु आशासानां ग्रहाशिषः मधुहेवाग्रतो भुङ्क्ते यतिर्वै गृहमेधिनां ग्राम्यगीतं न शृणुयाद यतिर्वञ्चरः क्वचित् शिक्षेत हरिणाद्बद्धान् मृगयोर्गीतमोहितात् नृत्यवादित्रगीतानि जुषन् ग्राम्याणि योषिताम् आसां क्रीडन् को वश्य ऋष्यशृङ्गो मृगीश्वतः जिह्वाति प्रमाथिन्या जनो विमोहितः मृत्युमृच्छत्य सद्बुद्धिं मीनस्तु बडिशैर्यथा इन्द्रियाणि जयन्त्यासु निराहारा मनीषिणः वर्जयित्वा तु रसनं तन्निरन्नस्य वर्धते तावज्जितेन्द्रियो न स्यात् विजितान्नेन्द्रियः पुमान् न जयेद्रसनं यावत् जितं सर्वं जिते रसे पिङ्गलानां वैश्यासीद् विदेहनगरे पुरा तस्या मे शिक्षितं किञ्चिन् निबोध नृपनन्दन सा स्वैरिण्ये कदा कान्तं सङ्केत उपनेष्यति अभूत्काले बहिर्द्वारि बिभ्रति रूपमुत्तमं मार्ग आगच्छतो वीक्ष्य पुरुषान् पुरुषर्षभ तच्छुल्कदान वित्तवतः कान्तान्मेनेऽर्थकामुका आगतेषु पयातेषु सा सङ्केतोपजीविनी अप्यन्यो वित्तवान् कोऽपि मामुपैष्यति भूरिदः एवं दुराशया ध्वस्त निद्राद्वार्यवलम्बिते अनिद्राद्वार्यवलम्बिते निर्गच्छन्ति प्रविशति निशीथं सम्पद्यत तस्या वित्ताशया शुष्यद वक्त्राया दीनचेतसः निर्वेदः परमो यज्ञे चिन्ता हेतुः सुखावहः तस्या निर्विण्णचित्ताया गीतं शृणु यथा मम निर्वेद आशापाशानां पुरुषस्य यथा ह्यसि नयंगा जात निर्वेदो देहबन्धं जिहासति यथा विज्ञान रहितो मनुजो ममतां नृप पिङ्गलोवाच अहो मेह मोह विततिं पश्यता विजितात्मनः या कान्ता दशतः कामं कामयेयेन बालिशा सन्तं समीपे रमणं रतिप्रदं वित्तप्रदं नित्यमिमं विहाय अकामदं दुःखभयादिशोकं मोहप्रदं तुच्छमहं भजेज्ञा अहो मयात्मा परितापितो वृथा सङ्केतवृत्त्यातिविग्रह्य वार्तया स्त्रैणान्नराद्यार्थे तृशोऽनुशोच्यात् कीर्तेन वित्तं रतिमात्मनेच्छति यदस्थेभिर्निर्मितवंशवस्य स्थूणं त्वचारोमनखैः पिनद्धं चरन्नवद्वारं गारमेतद् विन्मूत्रपूर्णं मधुपैतिकान्या विदेहानां पुरे यस्मिन् नहमेकैव मूढधीः यन्निमिच्छन्ति सत्यस्मात् आत्मदात् कामच्युतात् सुहृत्प्रेष्ठतमो नाथ आत्मा चायं शरीरिणां
तं विक्रियात्मनैवाहं रमेनेन यथा रमा क्रियत्प्रियं ते व्यभजन् कामाये कामदा नराः आद्यन्तवन्तो भार्याया देवा वा कालविद्रुताः नूनं मे भगवान् प्रीतो विष्णुः केनापि कर्मणा निर्वेदोऽयं दुराशाया यन्मे जातः सुखावहः मयिवं स्युर्मन्दभाग्यायाः क्लेशा निर्वेदहेतवः येनानुबन्धं निर्हृत्य पुरुषः सममृच्छते तेनोपकृतमादाय शिरसा ग्राम्यसङ्गताः त्यक्त्वा दुराशाः शरणं व्रजामि तमधीश्वरं सन्तुष्टा श्रद्धत्येते यथा लाभेन जीवति विहाराम्य मुनैवाहम् आत्मना रमणेन वै संसारकूपे पतितं विषयैर्मुषितेक्षणं ग्रस्तं कालाहीनात्मानं कोऽन्यस्त्रातुमधीश्वरः आत्मैव ह्यात्मनो गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं कालाहीना जगत्। श्री ब्राह्मण उवाच एवं व्यवसितम् अति दुराशां कान्ततर्षजां चित्तोपशमास्थाय शय्याम् उपविवेश सा आशा हि परमं दुःखं नैराश्यं परमं सुखं यथा संचिद्य कान्ताशां सुखं सुष्वाप पिङ्गला। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे अष्टमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्। श्री राधा वल्लभ लाल की जय। अपने गुरु माता पिता की जय। आज के आनंद की जय। हनुमान जी महाराज की जय। सब संतन की जय। सब भक्तन की जय। जय जय श्री सीताराम। जय जय श्री राधे। हर हर महादेव। तदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्।